श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् हनुमानकिलकं श्रीरामचन्द्ररप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः अथ ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषम् बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्परधिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटा मण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसा महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूण धनुर्बाणं पाणिनक्तञ्चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतमजं विभुं राम रक्षां पठेत् प्राज्ञ पापघ्निं सर्वकामदां मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दशो पातु पातु पातुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं जामदज्ञजित् मध्यं पातु खरद्वंसी नाभिञ्जाम्बवदाश्रयः सुग्रीवेशः कटिपातु सखिनीहनुमत्प्रभु ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपु एतां रामबलोपेतां सुकृती यः स सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणश्छद्मचारिणः न द्रष्टुमपि सक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापेर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारये करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामः कवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि माहर तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान्सनः प्रभु तरुणो रूपसंपन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जिनाम्बरो फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आतसज्जधनुषां वक्षया संगिनो, रक्षणाय मम रामलक्ष्मणा अग्रतः पठिष देव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मण रामो दाशिरथीशूरो लक्ष्मणानुचरो बलि काकुत्स्थपुरुषः पूर्ण कौसल्येयो वेद्यो यज्ञेश पुराणः पुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रम इत्येतानी जपै नित्यं मद्भक्त श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशय रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ती नामभिर्दिव्यैर् न ते संसारिणो नरामं नरा। लक्ष्मणपूर्वजं रघुवरं सुन्दरं, काकोत्स्थं करुणाणवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदशे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम, श्री राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम, रण राम, राम श्रीराम राम शरणं भव राम श्री राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालुर्नाण्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामा नास्ति परायणं परतरम् रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामोधर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनामततुल्यं रामनामवरानने रामनामवरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु